सुन्दरकाण्डं षट्षष्टितमसर्गः सीताभाषितप्रश्नः। एवमुक्तो हनुमता रामो दशरथात्मजः तं मनिं कृतये कृत्वा प्ररुरोध स लक्ष्मणः। तं तु दृष्ट्वा मनिश्रेष्ठं राघवः सोगकर्षितः नेत्राभ्याम् अश्रुपूर्णाभ्यां सुग्रीवमिदमब्रवीत् यथैव धेनुको स्रवति स्नेहाद्वत्सस्य वत्सला तथा ममाभीकृतयं मणिरत्नस्य दर्शनात् मणिरत्नमिदं तत्तं वैदेक्या शुभशुरेण मे वधूकाले यदा बद्धम् अधिकं मूर्ति शोभते अयं हि जलशम्भूदो मणिः सज्जनभूजितः यज्ञे परमदुष्टेन तत्तः सग्रेण धीमता इमं दृष्ट्वा मनिश्रेष्ठं यदा दादस्य दर्शनम् अद्याम् अवगतः सौम्य वैदेहस्य तथा विभोः अयं हि शोभते तस्याः प्रियायां मूर्तिमे मणिः अद्यास्य दर्शनेनागं प्राप्तं ताम् इव चिन्तये किमागसीता वैदेही ब्रूहि सौम्यः पुनः पुनः पिबाशोमिव धोयेन सिञ्चन्ति वाक्यवारिणा इदस्तु किं दुःखदरं यदिमं वारिशम्भवं मणिं पश्यामि सौमित्रे वैदेह्यम् आगतं विना चिरं जीवति वैदेही यदि मासं दरिष्यते न जीवयं क्षणमपि विना तामसि दीक्षणा नयमामपि तं देशं यत्र दृष्टा मम प्रिया न दिष्टेयं क्षणमपि प्रवृत्त्यम् लभ्य च कथं सा मम शुश्रोणि भीरुभीरुकूसती सता भयावहानां घोराणां मध्ये दृष्टति रक्षसां सारथिस्तिमिरोन्मुक्तो नूनं चन्द्र इवाम्बुदैः आवृतं वदनं तस्या न विराजति राक्षसैः किमागसीता हनुमं तत्पदः कथयाद्य मे एतेन खलु जीविष्ये भेषजेनादुरे यथा मथुरालाभा किमाग मम भामिनी मद्विहीना वरारोहा हनुमन् कथयस्व मे। इत्यासे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे षष्टितमः सर्गः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय।